ओम श्री कृष्णाय परब्रह्मणे नमः। अत श्रीमन्नारायणीयं विंशं दशकं ऋषभयोगीश्वरचरितवर्णनं। प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयद्रराजात् उदितो हि नाभिः त्वां दृष्टवान् इष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा। अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः। तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामतमेरुदेव्यां त्वमंशतो भूः ऋषभाभिधानः। अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः। त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यददासु वर्षं। जितेन्द्रदत्तां कमनीं जयन्तीम् अतोद्वहन् आत्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा। नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः। उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वित मुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां। परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः। शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं तवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ। अत श्रीमन्नारायणीये विंशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।